नमस्कार। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः। अद्य गुरुपूर्णिमायां दिवसे अहं हनुमद् उक्तिः प्रतिबिम्बं प्रस्तौमि। मयि जीवति भो रघुवीरलक्ष्मणो नैव मरिष्यति सः अहाहा कथं मरिष्यति सः कृत्वा झटति प्रचण्डं कोपं चतुर्दशं सखण्डं भुवनं व्याप्तम् उल्लिट्य अखिलं ब्रह्माण्डं यदि लक्ष्मणो मरिष्यति सः अहाहा कथं मरिष्यति सः मयि जीवति भो रघुवीर लक्ष्मणो नैव मरिष्यति सः अहाहा कथं मरिष्यति सः ग्रहीष्यामि गत्वा ब्रह्माण्डं वक्ष्ये देहि जीवनं दानं स्याद्यति शिष्टम् आयुष तस्य नूनलं लेखयिष्यति सः अहाहा कथं मरिष्यति सः मयि जीवति भो रघुवीर लक्ष्मणो नैव मरिष्यति सः अहाहा कथं मरिष्यति सः आरोहयामि ततः कैलासम् अनुनीयानेष्ये आशुतोषं कदाचित् सति असम्भवं मृत्युौ जीववत्स उत्तिष्ठ वदिष्यति सः अहाहा कथं मरिष्यति सः मयि जीवति भो रघुवीर लक्ष्मणो नैव मरिष्यति सः अहाहा कथं मरिष्यति सः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। धन्यवाद।